सर्वरोगनाशक श्री सूर्यस्तवराज स्तोत्रम् विनियोगः। ओम श्री सूर्यस्तवराज स्तोत्रस्य श्री वशिष्ठ ऋषिः अनुष्टुप् छन्दः। श्री सूर्यो देवता सर्वपापक्षयपूर्वक सर्वरोगोपशमनार्थे पाठे विनियोगः। ऋष्यादिन्यासः। श्री वशिष्ठ ऋषये नमः शिरसि, अनुष्टुप् छन्दसे नमः मुखे, श्री सूर्यदेवाय नमः हृदे, सर्वपापक्षयपूर्वक सर्वरोगापशमनार्थे पाठे विनियोगाय नमः अञ्जलो। ॐ रथस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे, दाडिमी पुष्पशङ्काशं पद्मादिभिः अलङ्कृताम्। ॐ विकर्तनो विवश्वाश्च मार्तण्डो भास्करो रविः, लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः, लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः, तपनः तापनः चैव शुचिः सप्ताश्ववाहनः, गभिस्तिहस्तो वृद्धश्च सर्वदेव नमस्कृतः। एकविंशतिः इत्येष स्तव इष्टः सदा मम, श्रीः आरोग्यकरः चैव धनवृद्धि यशस्करः, स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः। यः एतेन महाबहो द्वैसन्ध्ये स्मितोदये स्तौमि मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते। कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम्, एकजप्येन तत्सर्वं प्रणश्यति ममाग्रतः। एकजपश्च होमश्च सन्ध्योपासनमेव च, बलिर्मन्त्रोर्घमन्त्रश्च धूपमन्त्रस्तथैव च, अन्नप्रदाने स्नाने च प्रणिपाते प्रदक्षिणे, पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः। एवम् उक्त्वा तु भगवानः भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तरधीयत। शाम्भोऽपि स्तवराजेन स्त्वा सप्ताश्ववाहनः, पूतात्मानिरुजः श्रीमान् तस्मात् रोगात् विमुक्तवान्। श्री सूर्यनामावले विकर्तन विवस्वान मार्तण्ड भास्कर रवि लोकप्रकाशक श्रीमान् लोकचक्षु गृहेश्वरः, लोकसाक्षी त्रिलोकेश कर्ता हर्ता तमिस्रः, तपन तापन शुचि सप्ताश्ववाहन, गभिस्तिहस्त ब्रह्मा सर्वदेव नमस्कृत। आदित्यः प्रथमं नाम, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं च प्रभाकरः, पंचमं च सहस्रांशो, षष्ठं चैव त्रिलोचनः, सप्तमं हरेदश्वं च, अष्टमं तु अहर्पतिः, नवमं दिनकरः प्रोक्तं, दशमं द्वादशात्मकः, एकादशं त्रिमूर्तिश्च, द्वादशं सूर्य एव तु, द्वादशादित्यनामानि प्रातः काले पठेन्नरः, दुःस्वप्नो नश्यते तस्य, सर्वदुःखं च नश्यते। दद्रुकुष्ठहरं चैव दारिद्र्यं हरते ध्रुवं, सर्वतीर्थकरं चैव सर्वकामफलप्रदम्। यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः, औख्यमायुस्तथारोग्यं
लभते मोक्षमेव च। ॐ आदित्याय नमः। ॐ दिवाकराय नमः। ॐ भास्कराय नमः। ॐ प्रभाकराय नमः। ॐ सहस्रांशवे नमः। ॐ त्रिलोचनाय नमः। ॐ हरिदश्वाय नमः। ॐ विभावशवे नमः। ॐ दिनकराय नमः। ॐ द्वादशात्मकाय नमः। ॐ त्रिमूर्तये नमः। ॐ सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसहाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यन्ति शृण्वतः। ॐ आदित्यसविता सूर्यः पूषार्कः शीघ्रगो रविः भगवस्त्वष्टार्यमाहंसो हेदिस्तेजो निधिर्हरिः। दिननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसुरवेदकर्ता वेदांगो वेदवाहनः। हरेदश्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनी बोधको भानुर्भास्करः करुणाकरः। द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः। भूताश्रयो ग्रहपतिः सर्वलोकनमस्कृतः जपाकुसुमशङ्काशो भास्वान्दितिनन्दनः। ध्वान्ते भसिंहः सर्वात्मा लोकनेत्रो विकर्तनः। मार्तण्डो मिहिरः सूरस्तपनो लोकतापनः। जगत्कर्ता जगत्साक्षी शनैश्चर्पिता जयः। सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः। विवस्वानादिदेवश्च देवदेवो दिवाकरः। धन्वन्तरिर्व्याधिहर्ता दद्रुकुष्ठविनाशनः। चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः। दुःखशोकापहर्ता च कमलाकर आत्मभुः। नारायणो महादेवो रुद्रः पुरुष ईश्वरः। जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः। इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः। श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः। सौरिर्विधुन्तुदः केतुः कालः कालात्मको विभुः। सर्वदेवमयो देवः कृष्णः कामप्रदायकः। य एतैर्नामभिर्मर्त्यो भक्त्या स्तौति दिवाकरम्। सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः। पुत्रवान् धनवान् श्रीमान् जायते सनः संशयः। रविवारे पठेद्यस्तु नामान्येतानि भास्वतः। पीडा शान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः। सद्यः सुखमवाप्नोति चायुर्दीर्घं च निरुज्जम। श्रीसूर्य उवाच शाम्ब शाम्ब महाबाहो शृणु मे कवचं शुभं। त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतम्। यज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितम्। यद्धृत्वा च महादेवो गणानामधिपो भवत्। पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा। एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा
छन्दोनुष्टुबुदाहृतः श्रीसूर्यो देवताच्चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु घृणिर्मे पातु भालकम् सूर्यो व्यान्नयन् द्वन्द्वमादित्यः करणयुग्मकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चन्द्रबिम्बं विंशदाद्यं पातु मे गुह्यदेशकम् अक्षरोषो महामन्त्रः सर्वतन्त्रेषु गोपितः शिवो वह्निशमायुक्तो वामाक्षी बिन्दुभूषितः एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः गुह्यात् गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिः स्मृतः शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभम् श्रीपदं कान्तिदं नित्यं धनारोग्यविवर्धनं कुष्ठादिरोगशमन महाव्याधिविनाशन त्रिसन्ध्यं यः पठेन्नित्यमरोगे बलवान् भवेत् बहुना किमिहोक्तेन यद्यन्मनसि वर्तते ततत्सर्वं भवेत्तस्य कवचस्य च धारणात् भूतप्रेतपिशाचाश्च यक्षगन्धर्वराक्षसः ब्रह्मराक्षसवेताला न दृष्टुमपि तं क्षमः दूरादेव पलायन्ते तस्य संकीर्तनादपि ऊर्जपत्रे समालिख्य रोचना गुरुकुङ्कुमः रविवारे च संक्रान्त्यां सप्तम्यां च विशेषतः धारयेत् साधकश्रेष्ठ श्रीसूर्यस्य प्रियो भवेत् त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणे करे शिखायामथवा कण्ठे सोऽपि सूर्यो न संशयः इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधम् कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम् आज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमम् सिद्धिर्न जायतेस्तस्य कल्पकोटिशतैरपि ॐ रथस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे दाडिमी पुष्पशङ्काशं पद्मादिभिः अलङ्कृता ॐ विकर्तनो विवश्वाश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभिस्तिहस्तो वृद्धश्च सर्वदेव नमस्कृतः एकविंशतिः इत्येष स्तव इष्टः सदा मम श्रीः आरोग्यकरः चैव धनवृद्धियशस्करः स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः यः एतेन महाबहो द्वैसन्ध्ये स्मितोदये स्तौमि मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्वं प्रणश्यति ममाग्रतः एकजपश्च होमश्च सन्ध्योपासनमेव च बलिर्मन्त्रोर्घमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाते प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः एवम् उक्त्वा तु भगवानः भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तरधीयत शाम्भोऽपि स्तवराजेन स्त्वा सप्ताश्ववाहनः पूतात्मा निरुजः श्रीमान्
तस्मात् रोगात् विमुक्तवान्। श्रीसूर्यनामावले विकर्तन विवस्वान मार्तण्ड भास्कर रवि लोकप्रकाशक श्रीमान् लोकचक्षु गृहेश्वरः लोकसाक्षी त्रिलोकेश कर्ता हर्ता तमिस्रः तपन तापन शुचि सप्ताश्ववाहन गभिस्तिहस्त ब्रह्मा सर्वदेव नमस्कृत। आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं च प्रभाकरः पंचमं च सहस्रांशो षष्ठं चैव त्रिलोचनः सप्तमं हरेदश्वं च अष्टमं तु अहर्पतिः नवमं दिनकरः प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिश्च द्वादशं सूर्य एव तु द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःस्वप्नो नश्यते तस्य सर्वदुःखं च नश्यते दद्रुकुष्ठहरं चैव दारिद्र्यं हरते ध्रुवं सर्वतीर्थकरं चैव सर्वकामफलप्रदम् यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः औख्यमायुस्तथारोग्यं लभते मोक्षमेव च। ॐ आदित्याय नमः ॐ दिवाकराय नमः ॐ भास्कराय नमः ॐ प्रभाकराय नमः ॐ सहस्रांशवे नमः ॐ त्रिलोचनाय नमः ॐ हरिदश्वाय नमः ॐ विभावशवे नमः ॐ दिनकराय नमः ॐ द्वादशात्मकाय नमः ॐ त्रिमूर्तये नमः ॐ सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसहाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यन्ति शृण्वतः। ॐ आदित्यसविता सूर्यः पूषार्कः शीघ्रगो रविः भगवस्त्वष्टार्यमाहंसो हेदिस्तेजो निधिर्हरिः दिननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसुरवेदकर्ता वेदांगो वेदवाहनः हरेदश्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनी बोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रयो ग्रहपतिः सर्वलोकनमस्कृतः जपाकुसुमशङ्काशो भास्वान्दितिनन्दनः ध्वान्ते भसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः सूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चरपिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता
दद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः दुःखशोकापहर्ता च कमलाकर आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्विधुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः य एतैर्नामभिर्मर्त्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते सनः संशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडा शान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च निरुज्जम। श्रीसूर्य उवाच शाम्ब शाम्ब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतं यज्ञ ज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानां धिपो भवत् पठनात् धारणात् विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुदाहृतः श्रीसूर्यो देवताच्चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु घृणिर्मे पातु भालकम् सूर्यो व्यान्नयन् द्वन्द्वमादित्यः करणयुग्मकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चन्द्रबिम्बं विंशदाद्यं पातु मे गुह्यदेशकम् अक्षरोषो महामन्त्रः सर्वतन्त्रेषु गोपितः शिवो वह्नि समायुक्तो वामाक्षी बिन्दुभूषितः एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः गुह्यात् गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिः स्मृतः शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभम् श्रीपदं कान्तिदं नित्यं धनारोग्यविवर्धनं कुष्ठादिरोगशमन महाव्याधिविनाशन त्रिसन्ध्यं यः पठेन्नित्यमरोगे बलवान् भवेत् बहुना किमिहोक्तेन यद्यन्मनसि वर्तते ततत्सर्वं भवेत्तस्य कवचस्य च धारणात् भूतप्रेतपिशाचाश्च यक्षगन्धर्वराक्षसः ब्रह्मराक्षसवेताला न दृष्टुमपि तं क्षमः दूरादेव पलायन्ते तस्य संकीर्तनादपि ऊर्जपत्रे समालिख्य रोचना गुरुकुङ्कुमः रविवारे च संक्रान्त्यां सप्तम्यां च विशेषतः धारयेत् साधकश्रेष्ठ श्रीसूर्यस्य प्रियो भवेत् त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणे करे शिखायामथवा कण्ठे सोऽपि सूर्यो न संशयः इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधम् कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम् आज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमम् सिद्धिर्न जायतेस्तस्य
कल्पकोटिशतैरपि। ॐ रथस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे दाडिमी पुष्पशङ्काशं पद्मादिभिः अलङ्कृता। ॐ विकर्तनो विवश्वाश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभिस्तिहस्तो वृद्धश्च सर्वदेव नमस्कृतः। एकविंशतिः इत्येष स्तव इष्टः सदा मम श्रीः आरोग्यकरः चैव धनवृद्धि यशस्करः स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः। यः एतेन महाबहो द्वैसन्ध्ये स्तिमितोदये स्तौमि मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते। कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्वं प्रणश्यति ममाग्रतः। एकजपश्च होमश्च सन्ध्योपासनमेव च बलिर्मन्त्रोर्घमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाते प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः। एवम् उक्त्वा तु भगवानः भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तरधीयत। शाम्भोऽपि स्तवराजेन स्त्वा सप्ताश्ववाहनः पूतात्मा निरुजः श्रीमान् तस्मात् रोगात् विमुक्तवान्। श्रीसूर्यनामावली विकर्तन विवस्वान मार्तण्ड भास्कर रवि लोकप्रकाशक श्रीमान् लोकचक्षु गृहेश्वरः लोकसाक्षी त्रिलोकेश कर्ता हर्ता तमिस्रः तपन तापन शुचि सप्ताश्ववाहन गभिस्तिहस्त ब्रह्मा सर्वदेव नमस्कृत। आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं च प्रभाकरः पंचमं च सहस्रांशो षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वं च अष्टमं तु अहर्पतिः नवमं दिनकरः प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिश्च द्वादशं सूर्य एव तु द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःस्वप्नो नश्यते तस्य सर्वदुःखं च नश्यते दद्रुकुष्ठहरं चैव दारिद्र्यं हरते ध्रुवं सर्वतीर्थकरं चैव सर्वकामफलप्रदम् यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः औख्यमायुस्तथारोग्यं लभते मोक्षमेव च। ॐ आदित्याय नमः ॐ दिवाकराय नमः ॐ भास्कराय नमः ॐ प्रभाकराय नमः ॐ सहस्रांशवे नमः ॐ त्रिलोचनाय नमः ॐ हरिदश्वाय नमः ॐ विभावशवे नमः ॐ दिनकराय नमः ॐ द्वादशात्मकाय नमः ॐ त्रिमूर्तये नमः
ॐ सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसहाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यन्ति शृण्वतः। ॐ आदित्यसविता सूर्यः पूषार्कः शीघ्रगो रविः भगवस्त्वष्टार्यमाहंसो हेदिस्तेजो निधिर्हरिः। दिननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसुरवेदकर्ता वेदांगो वेदवाहनः। हरेदश्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनी बोधको भानुर्भास्करः करुणाकरः। द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः। भूताश्रयो ग्रहपतिः सर्वलोकनमस्कृतः जपाकुसुमशङ्काशो भास्वान्दितिनन्दनः। ध्वान्ते भसिंहः सर्वात्मा लोकनेत्रो विकर्तनः। मार्तण्डो मिहिरः सूरस्तपनो लोकतापनः। जगत्कर्ता जगत्साक्षी शनैश्चर्पिता जयः। सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः। विवस्वानादिदेवश्च देवदेवो दिवाकरः। धन्वन्तरिर्व्याधिहर्ता दद्रुकुष्ठविनाशनः। चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः। दुःखशोकापहर्ता च कमलाकर आत्मभुः। नारायणो महादेवो रुद्रः पुरुष ईश्वरः। जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः। इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः। श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः। सौरिर्विधुन्तुदः केतुः कालः कालात्मको विभुः। सर्वदेवमयो देवः कृष्णः कामप्रदायकः। य एतैर्नामभिर्मर्त्यो भक्त्या स्तौति दिवाकरम्। सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः। पुत्रवान् धनवान् श्रीमान् जायते सनः संशयः। रविवारे पठेद्यस्तु नामान्येतानि भास्वतः। पीडा शान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः। सद्यः सुखमवाप्नोति चायुर्दीर्घं च निरुज्जम। श्रीसूर्य उवाच शाम्ब शाम्ब महाबाहो शृणु मे कवचं शुभं। त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतम्। यज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितं। यद्धृत्वा च महादेवो गणानामधिपो भवत्। पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा। एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुधाहृतः। श्रीसूर्यो देवताच्चात्र सर्वदेव नमस्कृतः। यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः। प्रणवो मे शिरः पातु घृणिर्मे पातु भालकम्। सूर्यो व्यान्नयन् द्वन्द्वमादित्यः करणयुग्मकम्। अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः। ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी। चन्द्रबिम्बं विंशदाद्यं पातु मे गुह्यदेशकम्।
अक्षरोषो महामन्त्रः सर्वतन्त्रेषु गोपितः शिवो वह्निशमायुक्तो वामाक्षी बिन्दुभूषितः एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः गुह्यात् गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिः स्मृतः शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभम् श्रीपदं कान्तिदं नित्यं धनारोग्यविवर्धनं कुष्ठादिरोगशमन महाव्याधिविनाशन त्रिसन्ध्यं यः पठेन्नित्यमरोगे बलवान् भवेत् बहुना किमिहोक्तेन यद्यन्मनसि वर्तते ततत्सर्वं भवेत्तस्य कवचस्य च धारणात् भूतप्रेतपिशाचाश्च यक्षगन्धर्वराक्षसः ब्रह्मराक्षसवेताला न द्रष्टुमपि तं क्षमः दूरादेव पलायन्ते तस्य संकीर्तनादपि भूर्जपत्रे समालिख्य रोचना गुरुकुङ्कुमः रविवारे च सङ्क्रान्त्यां सप्तम्यां च विशेषतः धारयेत् साधकश्रेष्ठ श्रीसूर्यस्य प्रियो भवेत् त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणे करे शिखायामथवा कण्ठे सोऽपि सूर्यो न संशयः इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधम् कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम् आज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमम् सिद्धिर्न जायतेस्तस्य कल्पकोटिशतैरपि ॐ रथस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे दाडिमी पुष्पशङ्काशं पद्मादिभिः अलङ्कृता ॐ विकर्तनो विवश्वाश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभिस्तिहस्तो वृद्धश्च सर्वदेव नमस्कृतः एकविंशतिः इत्येष स्तव इष्टः सदा मम श्रीः आरोग्यकरः चैव धनवृद्धियशस्करः स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः यः एतेन महाबहो द्वैसन्ध्ये स्तिमितोदये स्तौमि मां प्रणतो भूत्वा सर्वपापः प्रमुच्यते कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्वं प्रणश्यते ममाग्रतः एकजपश्च होमश्च सन्ध्योपासनमेव च बलिर्मन्त्रोर्घमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाते प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः एवम् उक्त्वा तु भगवानः भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तरधीयत शाम्बोऽपि स्तवराजेन स्त्वा सप्ताश्ववाहनः पूतात्मा निरुजः श्रीमान् तस्मात् रोगात् विमुक्तवान् श्रीसूर्यनामावले विकर्तन विवश्वान मार्तण्ड भास्कर रवि लोकप्रकाशक श्रीमान् लोकचक्षु गृहेश्वरः लोकसाक्षी त्रिलोकेश कर्ता हर्ता तमिस्रः तपन तापन शुचि सप्ताश्ववाहन गभिस्तिहस्त ब्रह्मा सर्वदेव नमस्कृत आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः
तृतीयं भास्करः प्रोक्तं चतुर्थं च प्रभाकरः पंचमं च सहस्रांशो षष्ठं चैव त्रिलोचनः सप्तमं हरेदश्वं च अष्टमं तु अहर्पतिः नवमं दिनकरः प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिश्च द्वादशं सूर्य एव तु द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःस्वप्नो नश्यते तस्य सर्वदुःखं च नश्यते दद्रुकुष्ठहरं चैव दारिद्र्यं हरते ध्रुवं सर्वतीर्थकरं चैव सर्वकामफलप्रदम् यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः औख्यमायुस्तथारोग्यं लभते मोक्षमेव च। ॐ आदित्याय नमः। ॐ दिवाकराय नमः। ॐ भास्कराय नमः। ॐ प्रभाकराय नमः। ॐ सहस्रांशवे नमः। ॐ त्रिलोचनाय नमः। ॐ हरिदश्वाय नमः। ॐ विभावशवे नमः। ॐ दिनकराय नमः। ॐ द्वादशात्मकाय नमः। ॐ त्रिमूर्तये नमः। ॐ सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसहाराजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यन्ति शृण्वतः। ॐ आदित्यसविता सूर्यः पूषार्कः शीघ्रगो रविः भगवस्त्वष्टार्यमाहंसो हेलिस्तेजो निधिर्हरिः दिननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसुरवेदकर्ता वेदांगो वेदवाहनः हरेदश्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनी बोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रयो ग्रहपतिः सर्वलोकनमस्कृतः जपाकुसुमशङ्काशो भास्वान्दितिनन्दनः ध्वान्ते भसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः सूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चर्पिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः दुःखशोकापहर्ता च कमलाकर आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्विधुन्तुदः केतुः कालः कालात्मको विभो सर्वदेवमयो देवः
कृष्णः कामप्रदायकः य एतैर्नामभिर्मर्त्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते सनः संशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडा शान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च निरुज्जम। श्रीसूर्य उवाच शाम्ब शाम्ब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतम् यज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानामधिपो भवत् पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुधाहृतः श्रीसूर्यो देवताच्चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु घृणिर्मे पातु भालकम् सूर्यो व्यान्नयन् द्वन्द्वमादित्यः करणयुग्मकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चन्द्रबिम्बं विंशदाद्यं पातु मे गुह्यदेशकम् अक्षरोषो महामन्त्रः सर्वतन्त्रेषु गोपितः शिवो वह्नि समायुक्तो वामाक्षी बिन्दुभूषितः एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः गुह्यात् गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिः स्मृतः शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभम् श्रीपदं कान्तिदं नित्यं धनारोग्यविवर्धनम् कुष्ठादिरोगशमनं महाव्याधिविनाशनम् त्रिसन्ध्यं यः पठेन्नित्यमरोगे बलवान् भवेत् बहुना किमिहोक्तेन यद्यन्मनसि वर्तते ततत्सर्वं भवेत्तस्य कवचस्य च धारणात् भूतप्रेतपिशाचाश्च यक्षगन्धर्वराक्षसः ब्रह्मराक्षसवेताला न दृष्टुमपि तं क्षमः दूरादेव पलायन्ते तस्य संकीर्तनादपि भूर्जपत्रे समालिख्य रोचना गुरुकुङ्कुमः रविवारे च संक्रान्त्यां सप्तम्यां च विशेषतः धारयेत् साधकश्रेष्ठ श्रीसूर्यस्य प्रियो भवेत् त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणे करे शिखायामथवा कण्ठे सोऽपि सूर्यो न संशयः इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधम् कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम् आज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमम् सिद्धिर्न जायतेस्तस्य कल्पकोटिशतैरपि